श्रीरामो रघुनायको मधुरिपुः शान्तपरानन्ददः श्रीनाथ शरणागत प्रभुरपि श्रीमद्वराहो हरिः श्रीदामोदर केशवो वितनुता दासारशैलाधिपः श्रीशेषाचलगिरिव्यसो मधुरिपो यो भक्तवत्सलयुतः श्रीमत्स्वामी निवास कृद्रघुपतिर्नारायणो नन्दकः श्रीदेवेश्वर एव च प्रणतदो वेदान्तवेद्यो हरिः भक्तानामभयप्रदो वितनुता वेङ्कटनाथो हरिः श्रीनाथ मुकुन्द विष्णु मधुरिपु पुण्यप्रदो नन्दकः श्रीपद्माक्ष जनार्दनो रघुपति श्रीपतिरनन्तरः श्रीदामोदर केशवो मधुरिपु शौर्यप्रदो नन्दकः वेणुगोपरुको हरिर्वितनुता वेङ्कटनाथो हरिः श्रीकान्तः कमलापतिः प्रणतदो लीलानिवासो हरिः श्रीमत्स्वामी जनार्दनो रघुपतिर्नारायणो नन्दकः श्रीमद्वेदशिरोरत्नमकुटो यो भक्तरक्षाकरः वेङ्कटाचलनायको वितनुता वेङ्कटनाथो हरिः श्रीमत्स्वामी वेङ्कटेश जगतां त्राणप्रदो नन्दकः श्रीपद्माकर कटाक्षलक्षितरुष्यान्तः परानन्ददः श्रीनाथ